दशकं 61 विप्रपत्नी अनुग्रहः। ततश्च वृन्दावनतोऽतिदूरतो वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजाङ्गना कदम्बकानुग्रहणाग्रहं वहन्। ततो निरीक्ष्या शरणे वनान्तरे किशोरलोकं क्षुदितं तृषाकुलम् अदूरतो यज्ञपरान् द्विजान् प्रति व्यसर्जयोदीदिवियाचनाय तान् गतेष्वतोतेष्वभिधाय तेऽभिधां कुमारकेष्वोदनयाचिषु प्रभो। स्तुतिस्थिरा अप्यभिनिन्युरश्रुतिं न किञ्चिदूचुश्च महीसुरोत्तमाः अनादरात् खिन्नधियो हि बालकाः समाययुर्युक्तमिदं हि यज्वसु चिरादभक्ता खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते। निवेदय त्वं गृहिणीजनाय मां दिशेयुरन्नं करुणाकुला इमाः इति स्मितार्द्रं भवते रितागताः ते दारकादारजनं ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं बोध्यरसं गृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः विलोलपिञ्छं चिकुरे कपोलयोः समुल्लसत्कुण्डलमाद्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तताः तदा च काचित् त्वदुपाकमोद्यता गृहीतहस्ता दयितेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ आदाय भोजान्यनुगृह्यता पुनः त्वदङ्गसङ्गस्पृहयोञ्जतीर्गृहं विलोक्य यज्ञाय विसर्जयन्निमाः चकर्तभर्तॄनपिता स्वगर्हणान् निरूप्य दोषं निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैस्त्वम् अभिष्टुतो द्विजैः मरुत्पुराधीश निरुन्धि मे गदान्। श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।